तंत्री प्रकर्ष मधुरस्वनया विपन्त्य गायित्यनन्तचरितं तव नारदोऽपि भाषा समग्रमसत्कृतचारुरम्यं शेषाद्रिशेखर विभो तव सुप्रभातं भृङ्गावली च मकरन्दरसानुविद्धझङ्गारगीतनिनदै सहसेवनाय निर्यात्युपान्तसरसी कमलोदरेभ्यः शेषाद्रिशेखर विभो तव सुप्रभातं योषागणेन वरदध्निविमध्यमाने घोषालयेषु दधिमन्तनतीव्रघोषाः रोषात् कलिं विदधते ककुभश्च कुम्भाः शेषाद्रिशेखर विभो तव सुप्रभातं पद्मेशमित्रशतपत्रगतालिवर्गाः हर्तुं श्रियं कुवलयश्च निजाङ्गलक्ष्माः भेरीनिनादमिव बिभ्रति तीव्रनादं शेषाद्रिशेखर विभो तव सुप्रभातं श्रीमन्नभीष्टवरदाखिललोकबन्धो श्री श्रीनिवास जगदेकदयैकसिन्धो श्रीदेवतागृहभुजान्तर दिव्यमूर्ते श्रीवेङ्कटाचलपते तव सुप्रभातं श्रीमन्नभीष्टवरदाखिललोकबन्धो श्री श्रीनिवास जगदेकदयैकसिन्धो श्रीदेवतागृहभुजान्तर दिव्यमूर्ते श्रीवेङ्कटाचलपते तव सुप्रभातम् श्रीस्वामी पुष्करिणिकाप्लवनिर्मलाङ्गाः श्रेयोर्थिनो हरविरिञ्चि सनन्दनाद्याः द्वारे वसन्ति वरवेतः तोतमाङ्गाः श्री